नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमद् वेदव्यासेन विरचितायाः भगवद्गीतायाः ज्ञानविज्ञानयोगमिति सप्तम अध्यायात् समुद्धृतः पञ्चमः श्लोकः अहमत्र पठामि। अपरेयमिदस्त्वन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो ययेदं धार्यते जगत्। अथ श्लोकस्य पदच्छेदः अपरा इयम् इदः तु अन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो यया इदं धार्यते जगत्। अथ अन्वयः हे महाबाहो इयम् अपरा तु इदः अन्यां जीवभूतां यया इदं जगत् धार्यते मे परां प्रकृतिं विद्धि। अन्ते सारांशश्च भो पार्थ पृथिव्यरूपेण अष्टधा विभजितम् इति उक्तं मम प्रकृतिः अपरा भवति। तथापि अस्माद् विभिन्नं जीवस्वरूपं जगतः आधारीभूतं च प्रकृतिः मम परा प्रकृतिश्च भवति। एषः एव श्लोकस्य आशयः। धन्यवादः।